ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तनपुंसकलिङ्गप्रकरणे भवामः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र वयं दकारान्तेषु शब्देषु तत्र बेभिद् इति शब्दविषये किञ्च चेच्छित् इति शब्दविषये च दृष्टवन्तः। अस्य सर्वाणि अपि रूपाणि तत्र अस्माभिः साधितानि शब्दद्वयस्यापि। ततः चकारान्तानां शब्दानां पठनस्य आरम्भः कृतः। तत्र बेभिद् बेभिदि इत्यादिषु तत्र बहुवचने कश्चन विचारः मूले पठितः। शौ अल्लोपस्य स्थानिवत्वात् अझलन्तत्वान् ननुम् अजन्तलक्षणस्तु नुं न स्वादिविधौ स्वविधौ स्थानिवत्वाभावात् इति पङ्क्तिम् आदाय तत्र विस्तरेण व्याख्यायां विमर्शः कृतः। ततश्च तदेव उक्तमेव चकारान्तानां शब्दानाम् अस्माभिः पठनम् आरब्धं। तत्र चकारान्तेषु गवाच् शब्दः, गवाञ्च अथवा गवाच् इति शब्दः नकारयुक्तः गवाञ्च इति शब्दः तदभावे गवाच् इति शब्दः भवति। तत्र नाम कश्चन प्रश्नः, रुचिकरः प्रश्नः उपस्थापितः व्याख्यायां। जायन्ते नवसौ तथा मे च नव भ्यां भिस्भ्यां सङ्गमे भ्यां भिस्भ्यसां सङ्गमे षट्सङ्ख्यानि नवैव सुप्यथ जसि त्रीण्येव तद्वच्छसि चत्वार्यन्यवचस्सु कस्य विबुधाः शब्दस्य रूपाणि तज्जानन्तु प्रतिभा अस्ति चेत् निगदितुं षाण्मासिकोऽत्रावधिः इति। इमानि एतावन्ति नवोत्तरशतं रूपाणि भवन्ति। अतः तानि कस्य शब्दस्य रूपाणि सम्भवन्ति तावन्ति इति कथयन्तु यदि प्रतिभा अस्ति एतद् वक्तुं भवतां सविधे षाण्मासिकः अवधिः वर्तते। भवतां कृते षण्णां मासानां समयः दीयते इति विनोदपूर्वकम् उच्यते। यद्यपि अस्य उत्तरं देयं तर्हि षाण्मासानां किम्, अस्माकं कदाचित् ततोपि अधिकस्य कालस्य अपेक्षा स्यात्। नाम एतावत् पर्यन्तं सम्यक्तया अध्येतव्यः ग्रन्थः, ततः परं तत्र स्पष्टतां प्राप्नुयाम। अस्तु, तर्हि तदेव अस्मिन्नेव क्रमे तत्र अस्माभिः उत्तरं यद्दीयमानं वर्तते, यद्भोः इमानि रूपाणि एवं सम्भवन्ति। तत्र पद्यद्वयेन यदुत्तरं दीयमानं वर्तते तत्र प्रथमं पद्यं पठ्यमानम् अस्ति। तत्र उक्तं गवाक् शब्दस्य रूपाणि क्लीबे अर्चागतिभेदतः। नपुंसकलिङ्गे गवाक् इति शब्दस्य गवाक् इत्यत्रापि उत्तरपदत्वेन अञ्च् इति धातुः यः भवति क्विबन्तः, तस्य
गत्यर्थकोऽपि भवति, पूजनार्थकोऽपि भवति, पूजार्थोऽपि भवति। पूजार्थः तत्र अर्चाशब्देन गृहीतः वर्तते अत्र ग्रन्थकारेण। अतः अर्चनार्थगत्यर्थभेदेन तत्र गवाक्षब्दस्य यानि रूपाणि भवन्ति तानि कथयति असन्ध्यवं पूर्वरूपैः नवाधिकशतं मतम् इति। नाम असन्धिः नाम प्रकृतिभावद्वारा, अवङ्स्फोटायनस्य नैव सर्वत्र विभाषागोः इति प्रायः। पूर्वरूपम् अर्थात् अवङ्स्फोटायनस्य इत्यनेन नैव अवङ् इति अवङ् अर्थात् अवङ्स्फोटायनस्य इत्यनेन पूर्वरूपम् एङः पदान्तात् अति एवं खलु। तर्हि इत्येतैः त्रिभिः कार्यैः नवाधिकशतं मतम् इति। नाम नवाधिकशतं रूपाणि शतं रूपाणि भवन्ति इति मतम् इति। तत्र इति शब्दस्य अध्याहारः कर्तव्यः इति व्याख्यात्र उक्तमेव। गतपाठस्य अन्ते व्याख्यायाः याः पङ्क्तयः प्रवृत्ताः ताः एकवारं पठामि। असन्ध्यवं पूर्वरूपैः इत्यनन्तरं च शब्दः अध्याहर्तव्यः। शतम् इत्यनन्तरम् इति शब्दश्च नाम अन्वयसौकर्येण। तथा च गत्यर्थपूजार्थभेदनिबन्धनलोपतदभावाभ्यां सन्धि अवं पूर्वरूपैश्च गवाक्षब्दस्य रूपाणि नवाधिकशतमिति मतं सम्मतम् इत्यर्थः। नाम एवं रीत्या अन्वयो भवति। एतेन विंशत्याद्याः सदैकत्वे सङ्ख्याः सङ्ख्येयसङ्ख्ययोः एवम् इति कोशात् शतशब्दस्य सङ्ख्यापरत्वे गवाक्षब्दस्य रूपाणाम् इति भाव्यम्। सङ्ख्येयपरत्वे तु मतम् इति एकवचन अनुपपत्तिरिति निरस्तम् इति एतावान् विषयः व्याख्यागतः अस्माभिः स्पष्टः। तत्र अन्तिमपङ्क्तेः एकवारं पुनः समन्वयनं कृत्वा वयम् अग्रिमपाठे प्रवेक्ष्यामः। तत्र उक्तं खलु, नाम अन्वयमुखेन तत्र आदौ उक्तं नाम रूपाणि नवाधिकशतं रूपाणि नाम नवाधिकशतं रूपाणि इति मतं नाम इति सम्मतं वर्तते। तत्र कोशे विंशत्याद्याः सदैकत्वे सङ्ख्याः सङ्ख्ययोः नाम सङ्ख्याः सङ्ख्येये भवन्ति, सङ्ख्यार्थे च भवन्ति। अपि च इमाः विंशत्याद्याः सदा एकत्वे भवन्ति, परन्तु सङ्ख्येयार्थे एकत्वं भजन्ते। सङ्ख्यार्थे तु द्विबहुत्वे अपि स्तः इति तत्र कोशे एव अग्रे उच्यते। द्वित्वमपि भवति, बहुत्वमपि भवति इति। एतदर्थं सङ्ख्यानां काचित् ज्ञानं कोशानुरूपमपि अस्माकम् अपेक्षितं भवति। तत्र गतपाठे अपि उदाहृतमेव, यथा पञ्चवृक्षाः, एकः वृक्षः, दशबालकाः इत्यादिषु सङ्ख्याः सङ्ख्येये प्रयुज्यन्ते। सङ्ख्येये सन्ति इति न परिगण्यते यः पदार्थः, परिच्छिद्यते यः पदार्थः सङ्ख्यया, सः पदार्थः सङ्ख्येयः इति भवति। तत्र एवं सङ्ख्येयः भवति, परन्तु सङ्ख्येयार्थे प्रयुक्ता अस्ति सा सङ्ख्या इति वक्तुं शक्यते। ततः तत्र नाम सङ्ख्यार्थे नाम यथा जनानां विंशतिः अर्थात् 40 जनाः, जनानां विंशतयः अर्थात् बहवः जनाः
षष्टिः वा ततोपि ऊर्ध्वं। तर्हि एवं सङ्ख्यात्वं सङ्ख्येयत्वं च ज्ञेयं। प्रकृते किमुच्यते नाम इति कोशात् शतशब्दस्य सङ्ख्यापरत्वे गवाक्षब्दस्य रूपाणामिति भाव्यं। गवाक्षब्दस्य रूपाणां शतं। यदि शतशब्दस्य सङ्ख्यात्वं स्वीकुर्मः, सङ्ख्यात्वे शतशब्दः अस्ति तर्हि सङ्ख्येयपरत्वे तु, परन्तु सङ्ख्यात्वे एव स्वीकर्तव्यमिति नास्ति। श्लोकस्य अन्वयदृष्ट्या सङ्ख्यात्वे एव शतशब्दः स्वीकार्यः इति नास्ति। सङ्ख्येयपरत्वे तु मतम् इति एकवचन अनुपपत्तिः इति निरस्तम्। सङ्ख्येयपरत्वम् यदि स्वीकुर्मः तर्हि शतं मतम् इति एकवचनं नोपपद्यते इति वक्तुं न शक्नुमः। यतोहि सङ्ख्येये सा सङ्ख्या नित्य एकवचनान्ततया भवति इति। शतम् इत्यस्यैव विशेषणत्वेन मतम् इति यदि स्वीक्रियते तर्हि तत्र शतम् इति सङ्ख्यावाचकः शब्दः नित्य एकवचनान्तः सङ्ख्येयार्थे। यथा तद् 20 जनाः बहुवचने अस्ति, 20 इति शब्दः तु 20 इति पदं तु एकवचने एव अस्ति। एवमेव शतम् इत्यत्रापि भवति। अतः रूपाणि शतम् एवं रीत्या एकवचनं न भवितुमर्हति इति नास्ति। सङ्ख्यानां सा गतिः वर्तते। एतेषाम् अवस्थाविशेषे वचनविशेष एव भवति इति, लिङ्गविशेषश्च भवति। जनाः पुल्लिङ्गे, 20 इति स्त्रीलिङ्गे, 100 इति नपुंसकलिङ्गे, जनाः इति पुल्लिङ्गे। किञ्च जनाः इति सङ्ख्येयार्थे बहुवचने, 100 इति एकवचने एव भवति, द्विवचनम् अथवा बहुवचनं न भवति इति। एवं खलु। एवमेव सङ्ख्यार्थे यदि प्रयुक्तं तर्हि जनानां शतं जनाः इत्यर्थः। अथवा द्वित्वे तत्र द्विवचनमपि भवितुमर्हति। जनानां शते कोऽर्थः? 200 जनाः। जनानां शतानि अर्थात् बहवः जनाः। 1000 अपि तत्र अर्हन्ति। 10,000 अपि भवितुमर्हन्ति। यतोहि सहस्रे वा 10,000 वा तत्र 100 बहूनि शतानि अन्तर्भवन्ति। अतः सम्यक् इति तत्र गतपाठे अस्माभिः पठितम्। एतत् सम्बद्धम् एव अग्रेपि द्वित्राः पङ्क्तिद्वयं पङ्क्तित्रयं पठनीयम् अस्ति। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे 7मः पाठः हलन्तनपुंसकलिङ्गप्रकरणस्य सम्पन्नः। अधुना तावत् हलन्तनपुंसकलिङ्गस्य एवं किल। अधुना तावत् हलन्तनपुंसकलिङ्गप्रकरणस्य 8मः पाठः अस्माकं क्रमे अग्रे भवति आरब्धः। तत्र उच्यते सङ्ख्येयपरत्वमाश्रित्य इति शब्दम् अध्याहृत्य। नाम पूर्वमुक्तं खलु, नाम मतम् इति एकवचनं यत् प्रयुक्तं, शतं मतम् इति एकवचनं यत् प्रयुक्तं तन्न सम्भवति, तस्य अनुपपत्तिः भवति इति ये वदन्ति तेषां तद् मतं सम्यक् नास्ति, अथ सः विचारः सम्यक् नास्ति। सः तु विचारः अत्र निरस्तः भवति। तत्र कारणं कथयति। सङ्ख्येयपरत्वम् आश्रित्य नाम शतसङ्ख्यायाः, शतमिति सङ्ख्यावाचकस्य पदस्य अथवा शब्दस्य सङ्ख्येयपरत्वम् आश्रित्य इति शब्दम् अध्याहृत्य, नाम शतम् एतदनन्तरम् इति शब्दस्य अध्याहारं कृत्वा 9,100 रूपाणि इति मतम् इति अर्थाश्रयणात्। 9,100 रूपाणि एवं रीत्या अन्वयः। रूपाणि इति प्रथमे पादे वर्तते, 9,100 इति चतुर्थे पादे वर्तते इत्यर्थाश्रयणात्। नाम एवं रीत्या अर्थसङ्गतिः भवति इति।
तर्हि मतम् एवं रीत्या यदा अर्थः स्वीक्रियते तदा मतमिति शतम् इत्यस्य विशेषणत्वेन स्वीकर्तव्यमिति नास्ति। तदा तु मतमिति पृथक्तया एव एकं पदं भवति, तदा एव च सङ्गतिः वस्तुतः। शतम् इति मतं, परन्तु तत्र इति शब्दस्य अध्याहारस्तु कर्तव्यः भवति इति तु अस्ति। अग्रे तत्र उच्यते यद्वा शतशब्दस्य सङ्ख्येयपरत्वे अपि, सङ्ख्येयपरत्वं स्वीकृतं चेदपि शतशब्दस्य सङ्ख्येयपरत्वेपि शतम् इत्येकत्वाभिप्रायं मतम् इति एकवचनमित्यदोषः। आम्, तर्हि शतमिति एकत्वाभिप्रायमेव मतम् इति तस्य विशेषणत्वेनापि स्वीकर्तुं शक्यते, यदि तत्र इति शब्दस्य अध्याहारः न कर्तव्यः, तर्हि अपि उपायः अस्ति। शतमिति एकवचने विद्यमानस्यैव तद्विशेषणत्वेन अस्माभिः स्वीकरिष्यते, एवं किल? तस्य तदेव एकवचनत्वात् सङ्गतिः तत्र अस्माभिः वक्तव्या, एवं खलु? इति उभयथापि नाम तत्र सङ्गतिः दर्शिता। इति शब्दं पुरस्कृत्य नाम सङ्ख्येयत्वमेव, सङ्ख्येये एव अत्र शतशब्दः वर्तते, परन्तु सङ्ख्येयार्थे इति शब्दम् अध्याहृत्य तद्विना अपि सङ्गतिः अत्र भवितुम् अर्हत्येव इति उक्तं। सम्यक्। ततः अग्रे कथयति नवाधिकशतम् इति इत्येतत् प्रपञ्चयति। नाम नवाधिकशतं रूपाणि अत्र कथं भवन्ति एतस्य प्रपञ्चनं करोति अग्रिमश्लोकेन। तत्र कथयति स्वं सुप्सु नवेति, मूले श्लोकः पठितः खलु अस्माभिः। स्वं सुप्सु स्वं सुप्सु नव षड्भादौ षट्के स्युस्त्रीणि जश्शसोः चत्वारि शेषे दशके रूपाणि इति विभावय, एवं खलु? यदि प्रश्नस्य कर्त्रा अपि नवोत्तरशतं रूपाणि भवन्ति इति उक्तं, नाम तत्र तत्तु व्याख्यायाम् अस्माभिः पठितं, परन्तु प्रकृते कथयन् अस्ति, नाम एवमेव रीत्या तमेव विषयम् उत्तरत्वेन कथयन् अस्ति, नाम एवमेव रीत्या अत्र एतावन्ति रूपाणि भवन्ति इति। तर्हि तत्र एकैकस्य परिगणनं कुर्मः, एवं खलु? तर्हि तत्र व्याख्याता क्रमशः कथयति स्वं सुप्सु नव इति कथयति प्रत्येकम् इति शेषः, एवं खलु? सु अम् अपि च सुप्, सु अर्थात् प्रथमाविभक्तेः एकवचनम्, अम् द्वितीयाविभक्तेः एकवचनं, सुप् सप्तमीविभक्तेः बहुवचनम्। अत्र नवरूपाणि भवन्ति, एतेषु परतः नवरूपाणि, प्रत्येकमिति शेषः व्याख्याता कथयति, नाम आहत्य नव इति न प्रत्येकं। सुप्रत्ययपरतः नवरूपाणि गवाच् शब्दस्य अथवा गवाञ्च इत्यस्य, अं प्रत्ययपरतः नवरूपाणि, सुप् इति प्रत्यये स्वं सुप्सु, आम् सु अस्माभिः पूर्वं परिगणितः, सुप् पश्चादागच्छति, अतः पश्चादपि परिगणयितुं शक्यते। तत्र च नवरूपाणि भवन्ति, खलु? प्रत्येकं नवरूपाणि, तर्हि आहत्य प्रकृते 27 रूपाणि जातानि खलु? नव आहत्य 27। कथयति रूपाणि इति सर्वत्र अन्वेति, नाम रूपाणि नाम पूर्वस्मिन् न अस्मिन्नेव श्लोके अन्तिमे पादे रूपाणि इति विभावय, तत्र रूपाणि इत्यस्य अन्वयः सर्वत्र वर्तते इति भावः। पश्चात् किम् उक्तं व्याख्याता कथयति षड्भादौ षट्के स्युरिति। भादौ षट्के, मूले उक्तं खलु षड्भादौ षट्के स्युः, तत्र भादिषट्कं वर्तते सुऔजस् इत्यादिषु। किं तद्?
भ्यान्त्रयं तदेव परिगणना कुर्वन्नस्ति व्याख्याता। भिसि भ्यान्त्रये नाम भिस् इति एकः, भ्यान्त्रयं भ्यामान्त्रयं भ्यान्त्रयं समासः अस्ति। भ्यान्त्रये यथा मुनित्रयं मुनीनान्त्रयं मुनित्रयमेव भ्यामान्त्रयं भ्यान्त्रयं। तद्वत् कति जातानि? 4 नाम भिस् इति एकः, त्रयः भ्यामः, भ्यस्द्वयमपि वर्तते खलु। कति जातानि? 6 आहत्य नाम भादिः षट्कं 6 वर्तते इति भावः। भादिषट्के 6 एते प्रत्ययाः वर्तन्ते इत्यर्थः। कथयति? भ्यस्द्वये च प्रत्येकं 6 इत्यर्थः। एवं खलु। तर्हि एतेषु परेषु षट् रूपाणि भवन्ति। एवं खलु। तर्हि भिसि एकं षट्कं, भिसि 6 रूपाणि, भ्यान्त्रये अपि 6 रूपाणि, भ्यस्द्वये अपि 6 रूपाणि। तर्हि 6 एते सन्ति खलु भिसादयः। अत्र प्रत्येकं 6 रूपाणि। तर्हि आहत्य कति सन्ति एतानि? 36 एवं खलु। 6 इत्यस्य गुणनं 6 इत्यनेन कुर्मः तर्हि 36 जातानि। सम्यक्। एतावता 63 रूपाणि लब्धानि। अग्रे कथयति? 3 जश्शसोः इति। जशि शसि च 3 रूपाणि, प्रत्येकमिति शेषः। प्रत्येकम्। अतः 3 जसि परतः 3 शसि परतः कति लब्धानि? 6। तर्हि 63 पूर्वमासन् खलु। 6 तस्मिन् इतोपि योज्यते चेत् 9 षष्टिः भवन्ति। सम्यक्। अग्रे कथयति? 4 शेषे दशके। तृतीयः पादः अस्ति खलु। नाम शेषे दशके नाम एतावता अस्माभिः कति प्रत्ययाः परिगणिताः? नाम स्वादयः कति वर्तन्ते? 21 वर्तन्ते। सम्यक्। एतावता कति परिगणिताः? पश्यन्तु, कारिकां पश्यन्तु। सु अं सुप् 3 एते, भादिषट्कञ्च 6 ते। तर्हि 6 3 9। ततश्च जस् शस् अनयोः अपि परिगणनं कृतं। कति जातानि? 11। अवशिष्टाः कति सुपः इति चेत् 10। यतोहि 21 आहत्य वर्तन्ते किल। तेषां दशानां विषये उच्यन्ते। ते के अवशिष्टाः? ते यथा प्रथमायाम् औ न परिगणितः, द्वितीयायाम् औट् न परिगणितः, तृतीयायां टा न परिगणितः, चतुर्थ्यां ङे न परिगणितः, पञ्चम्यां ङसि, षष्ठ्यां ङस् ओस् आम् 3 अपि, सप्तम्यां ङीस् ओस् ङि ओस् एते 10 वर्तन्ते। तर्हि कथयति? तत्र उक्तं किं? 4 शेषे दशके नाम प्रत्येकं व्याख्याता कथयति? प्रत्येकमिति शेषः। तत्र अवशिष्टाः ये 10 प्रत्ययाः तेषु प्रत्ययेषु परतः 4 रूपाणि भवन्ति। तर्हि आहत्य कति? 40 इमानि भवन्ति। पूर्वं कति जातानि आसन्? 9 9 पुनः 40 एतं योजयामः ये चेत् 9,100 रूपाणि भवन्ति। एवं खलु। इति परिगणनं। यद्यपि एतावता परिगणनमेव विहितं वर्तते, कथं तानि रूपाणि कानि च भवन्ति, नाम प्रक्रिया कथं, तत्र प्रक्रियानुरोधेन कथं तानि सिद्ध्यन्ति इति तु अस्माभिः अधुना अग्रे पठनीयं वर्तते। एवं खलु। अतः तत्र अग्रे किम् अस्ति, कथम् इमानि 9,100 रूपाणि लप्स्यन्ते इति द्रष्टव्यं वर्तते। सद्यः अस्माभिः 9,100 एव साधनीयानि वर्तन्ते। पश्चात् अत्रैव
सप्तविंशत्युत्तरपञ्चशतं रूपाणि अस्माभिः साधनीयानि सन्ति। अतः तदर्थमपि अस्माभिः अग्रे क्रमशः गम्यते। सम्यक् भवतु नाम। आं तर्हि व्याख्याता अग्रे कथयन् अस्ति। व्याख्यायां प्रवेशात् पूर्वम् एतावता किं पठितं तद् इति चेत् श्लोकद्वयेन प्रश्नकर्तुः उत्तरं दत्तम्। एतावन्ति रूपाणि भवन्ति भोः, तच्च गवाक् शब्दस्य सम्भवन्ति। गवाक् शब्दे एतावन्ति रूपाणि, 900 रूपाणि। गवाच् च चकारान्तः, गवाच् इति शब्दे एतावन्ति रूपाणि भवन्ति। अतः तानि इमानि रूपाणि अस्माभिः तत्र इदानीं साधनीयानि वर्तन्ते इति उच्यते। सम्यक्। तर्हि तत्र कथयति व्याख्याता। स्वं सुप्सु नव इति एतद् उपपादयति। इदानीं श्लोकं क्रमशः, श्लोके यः विषयः उक्तः तं विषयं क्रमशः कथयन् अस्ति। स्वं सुप्सु नव, तथा हि इति मूले पश्यन्तु। तथा हि नाम एवं रीत्या भवन्ति, पश्यन्तु कथं भवन्ति इमानि रूपाणि। गाम् अञ्चति इति मूले पश्यन्तु। गाम् अञ्चति इति विग्रहे ऋत्विग्-तद्ऋग-सर्ग-दिगुष्णिकञ्च-युजिकृञ्च-अञ्च इति यत् सूत्रम् अस्माभिः पठितं कथयति। आदिना क्विप् नाम ऋत्विगादिना नाम ऋत्विग् इत्यादिना सूत्रेण क्विप्ना क्विन् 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 प्रत्ययो भवति। गो अञ्च क्विन्, गाम् अञ्चति इति लौकिकविग्रहः। अलौकिकविग्रहः गो अम् अञ्च क्विन्, क्विनः सर्वलोपः भवति। ततश्च ततः अपि तदेव आदौ उपपदमतिङ्गित्यनेन उपपदसमासः भवति। प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति। गो अञ्च क्विन्, क्विनः सर्वलोपः गो अञ्च इत्यस्य तदेव कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वं लभ्यते। सम्यक्। ततः नाम समासगतं प्रातिपदिकत्वमपि अस्ति एव। तर्हि तत्र किमुक्तम् इत्यादिना क्विन् इत्युक्तं खलु। व्याख्याता कथयति गां गच्छति पूजयति वा इत्यर्थः। अर्थद्वयमस्ति खलु अञ्चधातोः, अतः अर्थद्वयमत्र किं लप्स्यते। गां गच्छति, गत्यर्थकः अञ्चधातोः यदि स्वीकर्तव्यः तदा गां गच्छति इति अर्थः। अञ्चधातोः यदा पूजार्थः स्वीकर्तव्यः तदा गां पूजयति इति च अर्थः तत्र लभ्यते। सम्यक्। ततः क्विनि उपपदसमासे सुब्लुकि एवं किल, नाम क्विनि परतः उपपदसमासः भवति इति उक्तमेव। सुब्लुकि तदपि उक्तमेव। गो अञ्च इति स्थिते, गो अञ्च इति स्थितिः इति या स्थितिः भवति कथयति। इति स्थिते प्रक्रियां दर्शयति, नाम इत्यस्यां स्थितौ प्रक्रियां तत्र प्रदर्शयति। कथं कथयति गतौ न लोप इति। सम्यक्। मूले उक्तं खलु गतौ न लोपः, नाम यदा अञ्चधातोः गत्यर्थकत्वं स्वीक्रियते। यतोहि 900 रूपाणां साधनाय गत्यर्थकः पूजार्थकः च अञ्चधातोः अपेक्षितः। नाम अर्थद्वयव्यत्यासेन एतानि रूपाणि सेत्स्यन्ति। किञ्च तत्रापि असन्धिकार्यं नाम प्रकृतिभावम् अमनादेशं पूर्वरूपञ्च आदाय इमानि रूपाणि सेत्स्यन्ति। अतः एतेषां सर्वत्र चर्चा अग्रे भविष्यति। अस्तु। गतौ न लोपः इत्युक्तं खलु, नाम कथयन्नस्ति गत्यर्थकत्वे, नाम गो अञ्च इत्यत्र अञ्च इति धातोः गत्यर्थकत्वं यदा स्वीक्रियते तदा अनिदितां हलोपधायाः क्ङिति इति सूत्रं पूर्वं पठितं खलु।
कथयति इति नस्य लोपः इत्यर्थः। अनेन सूत्रेण नकारस्य तत्र लोपः भवति। सम्यक्। ततः तत्र गवाक् गवाग् इति रूपद्वयं प्रथमपुरुषस्य एकवचने सिद्ध्यति। एवं खलु? तदेव कथयन् अस्ति। गो अच् इति ततः पूर्वम् अवङ्स्फोटायनस्य इति मूले उच्यमानं वर्तते खलु। गो अञ्च् इति अस्माकं सविधे स्थितिः भवति। तत्र नस्य लोपः नाम ञकारादपि पूर्वं तत्र नकारः भवति खलु मूलधातौ। तस्य अनिदिताम् इत्यनेन लोपे सति किम् अवशिष्यते? गो अक् इति अवशिष्यते खलु। तदेव गवाक् गवाग् इति रूपं कथम् आयातमिति पुनः अग्रे कथयति सरलतया व्याख्याता। गो अच् स नाम सुप्रत्ययः आगच्छति। गो अच् स गो अच् अम् द्वितीया विभक्तेः एकवचनस्यापि चर्चां कुर्वन् अस्ति। इति स्थिते नाम अस्यां स्थितौ स्वमोर्लुकि यतोहि नपुंसकलिङ्गे अयं शब्दः हलन्तनपुंसकलिङ्गप्रकरणे वयं स्मः। स्वमोर्लुकि अक्लीबस्य इति पर्युदासात् नाम अक्लीबस्य इति निषेधः उच्यते। क्व? सुडनपुंसकस्य इत्यत्र सर्वनामस्थानत्वाभावेन नाम अनुपुंसकस्य एव सुट् सर्वनामस्थानसंज्ञकः भवति। नपुंसकस्य सुट् तु सर्वनामस्थानसंज्ञकः न भवति। एवं खलु? तदेव कथयति सर्वनामस्थानत्वाभावेन उविदचामिति नुमभावे उविदचाम सर्वनामस्थाने च सम्बुद्धौ इत्यनेन सूत्रेण नुम् न भवति। सम्यक्। कथयति ओकारस्य अमङादेशे सवर्णदीर्घः ओकारः यः वर्तते तस्य स्थाने अमङादेशः भवति। यतोहि गो अच् इत्यस्यां स्थितौ गो अच् सु गो अच् अम् स्वमोः तु लोपः जातः। गो अच् इत्येव अवशिष्टं। सम्यक्। कथयति ओकारस्य अमङादेशे सवर्णदीर्घः। तर्हि गो इत्यत्र यः गकारोत्तरवर्ती ओकारः वर्तते तस्य स्थाने अव इति नाम ङित्वात् अन्तावयवः भवति। अन्त्यावयवः भवति। अव इति आदेशः कृतश्चेत् ग अव अच् गवाच् सवर्णदीर्घः। कथयति जस्त्वचर्त्वे इति भावः खलु। गवाच् इति चकारस्य कुत्वेन आदौ गकारेण आगन्तव्यं खलु। नैव ककारेण आगन्तव्यं। तदनन्तरं तस्य जष्ट्वेन गकारेण झलाञ्जषन्ते इत्यनेन तदनन्तरं वावसाने इति चर्त्वेन गवाक् गवाग् इति रूपद्वयं। सम्यक्। तर्हि एतावता सु प्रत्यये परतः अथवा अमि परतः रूपद्वयम् अस्माभिः लब्धं खलु। स्वं सु खलु। सुप्रत्यये अं प्रत्यये सुपि च परतः नवरूपाणि भवन्ति। तत्रापि सुप्रत्यये परतः अस्माभिः एतावता अं प्रत्ययोपि अं विभक्तिः अपि युगपदेव स्वीकृता वर्तते। अत्र सुविभक्तौ परतः अं विभक्तौ च परतः रूपद्वयं केवलं साधितं वर्तते। 8 रूपाणि इतोपि साधनीयानि सन्ति। सम्यक्। अपि च एषा यात्रा आरब्धा वर्तते नवोत्तरशतस्य रूपाणां साधनाय। सम्यक्। तदपि बुद्धौ स्थापनीयम्। समीचीनं। कथयति सर्वत्रेति मूले पश्यन्तु। सर्वत्र विभाषा गोः इति प्रकृतिभावे गोक्। इदानीं पश्यन्तु तत्र प्रथमश्लोकस्य द्वितीयां पङ्क्तिं पश्यन्तु। असन्ध्यवं पूर्वरूपैः इति खलु उच्यते। तर्हि असन्धिः नाम प्रकृतिभावः। सः प्रकृतिभावः अत्र उच्यमानः वर्तते। तत्र मूले उक्तं खलु सर्वत्र विभाषा इति प्रकृतिभावे। व्याख्याता कथयति सर्वत्रेति नाम अवङादेशस्य वैकल्पिकत्वात्। यतोहि अवङादेशः अवङ्स्फोटायनस्य इत्यनेन अवङादेशः यः उच्यते सः तु नित्यः नास्ति, विकल्पेन प्रवर्तते इति सन्धिप्रकरणे अस्माभिः पठितम्। एवं खलु।
अवङादेशस्य वैकल्पिकत्वात् तदभावपक्षे नाम अवङादेशाभावपक्षे सर्वत्र विभाषा गोः इति प्रकृतिभावात् एवं किल। सर्वत्र विभाषा गोः इत्यनेन प्रकृतिभावः भवति। एङः पदान्तादिति इति पूर्वरूपस्याप्यभावे सति इत्यर्थः। एङः पदान्तात् अति इत्यनेन तत्र पूर्वरूपस्यापि अभावे सति तत्र इदं रूपं भवति। पूर्वरूपस्य अभावः तदेव प्रकृतिभावात् लभ्यते इति भावः। अतः गो अक् गो अग् इति रूपद्वयं लब्धम् इतोपि प्रकृतिभावद्वारा। सम्यक्। तर्हि आहत्य कति रूपाणि जातानि? 4 रूपाणि। सुप्रत्यये परतः अपि 4 रूपाणि, अं प्रत्यये परतः अपि 4 रूपाणि लब्धानि। अग्रे कथयति पूर्वरूप इति। मूले पश्यन्तु। पूर्वरूपे गोक् गोग् कथयति अवङः प्रकृतिभावस्य च अभावे अवङ् यस्मिन् पक्षे न भवति, प्रकृतिभावोऽपि यस्मिन् पक्षे न भवति, तत्र गो अक् इत्येव खलु स्थितिः लभ्यते। तत्र पूर्वरूपं भवति। एङः पदान्तादति इति पूर्वरूपे सति इत्यर्थः इति कथयति। तर्हि गोक् गोग् इत्येवं रीत्या रूपद्वयं सुप्रत्यये परतः अथवा अं प्रत्यये परतः इतोपि वृद्धम् अर्थात् अधिकं जातं। तर्हि आहत्य कति रूपाणि जातानि? सुप्रत्यये परतः 6 रूपाणि जातानि, अं प्रत्यये परतोऽपि 6 रूपाणि जातानि। तदेव कथयति तदेवं गत्यर्थकत्वे 6 रूपाणि नाम गत्यर्थकत्वे प्रकृते आहत्य 6 रूपाणि अत्र भवन्ति इति भावः। सम्यक्। इति गत्यर्थ नाम अञ्च गो अञ्च इत्यवस्थायाम् अञ्च धातुः यत्र गत्यर्थकः स्वीक्रियते तद् गत्यर्थपक्षे इमानि रूपाणि भवन्ति। इदानीं पूजार्थः अपि अस्ति। तस्य पूजार्थे 3 रूपाणि अत्र इतोपि वृद्धानि भविष्यन्ति। तत् कथं तद् द्रष्टव्यमस्ति। कथयति नाञ्चेह पूजायाम् इति नलोपाभावात् एवं खलु। पूजार्थः यदा अञ्चधातोः भवति तदा तत्र अनिदितां हलोपधायाः ङिति इत्यस्य निषेधः खलु उच्यते। पठितः सः निषेधः अस्माभिः केन? नाञ्चेः पूजायाम् इत्यनेन सूत्रेण। एवं किल। कथयति नलोपाभावात् गो अञ्च इत्यस्मात् स्थितिः का मूलतः? गो अञ्च। कथयति स्वमोर्लुकि स्वमोर्नपुंसकात् इत्यनेन गो अञ्च इत्येव स्थितिः लभ्यते। चकारस्य संयोगान्तलोपे चकारः यः वर्तते तस्य संयोगान्तलोपः भवति निमित्तापाये नैमित्तिकस्याप्यपायः। नाम चकारः एव यदि ततः गतः तर्हि तदाश्रितं परसवर्णकार्यमपि तत्र न तिष्ठति। तदाश्रितं परसवर्णकार्यं न तिष्ठति तर्हि परसवर्णकार्याभावे अनुस्वारोऽपि न तिष्ठति। अनुस्वारः नास्ति चेत् तर्हि नाम परसवर्णत्वं नास्ति चेत् तर्हि अनुस्वारः भवति। अनुस्वारः नास्ति चेत् तर्हि कः अवशिष्यते? अनुस्वारः यस्य स्थाने आगतः सः अवशिष्यते। कः सः? नकारः। सम्यक्। तदेव कथयति चकारस्य संयोगान्तलोपे नकारस्य तर्हि गो अन् इति खलु लब्धम् एतावता। गो अन् कथयति नकारस्य क्विन् प्रत्ययस्य कुः इति कुत्वेन ङकारः एवं खलु। क्विन् प्रत्ययस्य कुः इति सूत्रं पूर्वं पठितमेव वर्तते। अतः प्रकृते कुत्वेन ङकारः भवति कस्य? नकारस्य स्थाने। सम्यक्। अतः एतावता तर्हि किमायातं? गोङ् इति। कथयति ततः अवङि नाम अवङादेशः भवति। एवं खलु। प्रकृतिभावे पूर्वरूपे च 3 रूपाणि इति भावः। मूले पश्यन्तु। तत्र अवङादेशे सति गवाङ् इति रूपम्। अवङादेशे सवर्णदीर्घे च सति गवाङ् इति रूपम्। तत्र पूर्वरूपे सति गोङ् इति रूपम्। अवङादेशाभावे पूर्वरूपे सति गोङ् इति रूपम्।
तृतीयं रूपं मूले पश्यन्तु गो अङ् इति प्रकृतिभावना यत्र अवङादेशः न भवति प्रकृति तत्र प्रकृतिभावत्वात् पूर्वरूपमपि न भवति तत्र प्रकृतिभावे सति गो अङ् इति रूपं भवति। व्याख्याता कथयति पूर्वोदाहृतषड्रूपसङ्कलनया नाम पूर्वं षड्रूपाणि यानि उदाहृतानि तत्र सङ्कलनया तत्र इमानि त्रीणि रूपाणि यानि अञ्चधातोः तत्र नलोपाभावपक्षे लब्धानि तानि आहत्य इमानि नव भवन्ति तदेव कथयति सौ नवरूपाणि इति भावः। सम्यक् अमी अपि नवरूपाणि एवमेव भवन्ति भेदो नास्ति यतोहि प्रक्रिया समाना एवं खलु। तर्हि गवाक् गवाग् गो गवाक् गवाग् गो अक् गो अग् गोक् गो गोग् गवाङ् गोङ् गो अङ् एवं रीत्या नवरूपाणि अत्र अस्माभिः साधितानि। सम्यक् तर्हि नवोत्तरशते रूपेषु नवरूपाणि साधितानि। इदानीं शतं रूपाणि इतोपि साधनीयानि वर्तन्ते। नाम आहत्य सर्वासु विभक्तिषु गवाञ्च अथवा गवाच इति शब्दस्य अथवा गो अञ्च गो अच् इति शब्दस्य गो अञ्च इति शब्दः तदेव गत्यर्थपक्षे भवति यतोहि नलोपः तत्र भवति। वस्तुतः तदेव गो अञ्च इत्येव मूलस्थितिः। ततः एव गत्यर्थं दृष्ट्वा पूजार्थं दृष्ट्वा च तत्तत्प्रत्यये परतः नलोपः भवति वा न वा इति निर्णीयते। सम्यक् भवतु। ततः अग्रे इदानीं द्विवचनविषये उच्यते। द्विवचने औ परतः कति रूपाणि भवन्ति इति अस्माभिः पूर्वं किं पठितं? चत्वारि शेषे दशके इत्यत्र अवधानं कुर्वन्तु। शेषे दशके नाम प्रथमायां पङ्क्तौ तत्र परिगणिताः ये प्रत्ययाः स्वं सुप्सु नवषड्भादौ स्वं सुप्सु नवषड्भादौ षट्के स्युस्त्रीणि जशसोः इति एतान् इति अत्र ये एकादशप्रत्ययाः परिगणिताः तान् एकादशप्रत्ययान् विहाय ये दशप्रत्ययाः अवशिष्टाः तेषु प्रथमाविभक्तेः द्विवचनसंज्ञकः औ इति प्रत्ययः अन्तर्भवति एवं खलु। अतः तत्र अस्माभिः अधुना अवधानं कर्तव्यम्। अत्र सम्यक्तया यदि एकत्र अवगतं नाम प्रथमाविभक्तेः द्विवचने चत्वारि रूपाणि भवन्ति इत्युक्तं खलु। शेषे चत्वारि शेषे दशके इमानि चत्वारि रूपाणि सुष्ठुतया यदि साधितानि तर्हि द्वितीयाविभक्तेः द्विवचने तत्र आयास एव नास्ति सरलतया एव सर्वाणि रूपाणि तत्रापि सिद्धानि भवन्ति एवं किल। कथयति औङः शीति कथयति गत्यर्थकत्वे न लोपे तत्र गत्यर्थकत्वपक्षे नाम गो अञ्च औ इत्यवस्थायां नकारस्य लोपः भवति। सम्यक् गो अच् कथयति औङशी भावे नपुंसकाच्च इत्यनेन सूत्रेण औ इत्यस्य स्थाने शी इति आदेशः खलु उच्यते। कथयति शीभावे च सति अक्लीबस्य इति पर्युदासात् क्व सुडनपुंसकस्य इत्यत्र उच्यते एवं खलु। कथयति अक्लीबस्य इति पर्युदासात् असर्वनामस्थानतया नाम सर्वनामस्थानत्वं न भवति भत्वात् अतः भत्वं लभ्यते कस्य गो अच् इति शब्दस्य। सम्यक् तेन किम् अचः इति अल्लोपे अचः इति सूत्रं पूर्वं पठितं खलु तस्मै भत्वम् अपेक्षितं भवति। भत्वमत्र अस्ति एव
वा न वा यचिभम् इत्यनेन कथयति अचः इति अल्लोपे तर्हि अचः इत्यनेन गो अच् इत्यवस्थायाम् अच् इत्यस्य नाम कृत नलोपस्य अञ्च् इति धातोः अच् यः अवशिष्टः तस्य अकारस्य लोपः क्रियते एवं खलु उदीचः प्रतीचः इत्यादीनाम् उदाहरणानां सिद्धिवेलायाम् अस्माभिः तत् साधितं तत्सूत्रं पठितं हलन्तपुल्लिङ्गाधिकारे एवं खलु कथयति अचः इति अल्लोपे तर्हि किमवशिष्टं गो च औ स्थाने इ गोची इत्येकमेव रूपम् एवं खलु एकमेव रूपं भवति गोची तावदेव गत्यर्थकपक्षे इदं नाम अञ्चधातोः गत्यर्थः यस्मिन् पक्षे स्वीक्रियते तस्मिन् पक्षे कथयति अकारस्य लुप्तत्वेन अवङाद्यसम्भवात् नाम अकारः एव लुप्तः यदि तर्हि तत्र अवङादयः न सम्भवन्ति यतोहि गोशब्दस्य अवङ् भवति अचि परतः तत्र अच् परत्वेन निमित्तेन आश्रीयते एवं खलु अतः अवङादीनां तत्र सम्भवः एव न भवति इति उक्तं सम्यक् अग्रे उच्यते पूजायां त्विति इति नाम गत्यर्थपक्षे एकमेव रूपं तर्हि त्रीणि रूपाणि इतोपि साधनीयानि वर्तन्ते यतोहि चत्वारि शेषे दशके इत्युक्तं तस्मिन् दशके अयम् औ प्रत्ययोऽपि भवति कथयति अग्रे पूजायां त्विति मूले उक्तं खलु क्व उक्तम् पश्यन्नस्मि पूजायां कथयति अलुप्तनकारत्वात् नाम नाञ्चेः पूजायाम् इत्यनेन नकारस्य लोपः न भवति अचः इत्यल्लोपः नेरिभावः सम्यक् लुप्तनकारस्य एव अचः इति प्रवृत्तिः भवति यत्र नकारः न लुप्यते तत्र तु अचः इति अल्लोपः न भवति इति भावः सम्यक् इति अस्माभिः पूर्वं पठितं कथयति इति अल्लोपः नेरिभावः कथयति तथा च औङि त्रीणि रूपाणि एवं खलु तत्र मूले पश्यन्तु नस्य कुत्वेन ङः इत्युक्तं खलु नाम तदेव गो अञ्च् इति स्थितिः लभ्यते खलु तत्र चकारस्य संयोगान्तलोपः नकारः यः वर्तते तस्य स्थाने तत्र कुञ् प्रत्ययस्य कुः इत्यनेन ङकारः कुत्वेन ङकारः आगच्छति गो अङ् सम्यक् ततश्च अवङ्स्फोटायनस्य इत्यनेन अवङादेशः सवर्णदीर्घः गवाङ् इति रूपं भवति नैव पूजायां तु तथा न अहं पूर्वं पठन्नस्मि मूले अधः गच्छन्तु पूजायां तु गवाञ्चि गो अञ्चि गोञ्ची इति एवं गोची इति गत्यर्थकपक्षे साधितं खलु रूपम् तर्हि पश्यन्तु तथा नास्ति पुनः वदामि गवाञ्चि अर्थात् गवाञ्चि इति शब्दः अस्ति चकारलोपः न भवति यतोहि पदस्य अन्ते संयोगः नास्ति अयम् अतः भत्वम् अत्र वर्तते ततः गवाञ्च् ई एवं खलु औ स्थाने इ इति आदेशः कृतः एव वर्तते नपुंसकाच्च इत्यनेन अतः गवाञ्च इ गवाञ्ची इति एकं रूपम् अवङादेशपक्षे ततः अवङादेशाभावपक्षे प्रकृतिभावे च सर्वत्र विभाषा गोः सम्यक् गो अञ्ची इति द्वितीयं रूपं प्रकृतिभावाभावे पूर्वरूपे च गोञ्ची इति त्रीणि रूपाणि इतोपि लब्धानि भवन्ति तत्र व्याख्याता कथयन्नस्ति तथा च औङि त्रीणि रूपाणि कथयति पूर्वोदाहृत एकरूपसङ्कलनया नाम पूर्वं गत्यर्थपक्षे एकं रूपं साधितं खलु तत्र त्रीणि इतोपि इमानि योज्यन्ते प्रत्येकं चत्वारि रूपाणि
नाम प्रकृते चत्वारि रूपाणि भवन्ति। प्रत्येकं नाम प्रथमाविभक्तेः द्विवचने अपि चत्वारि रूपाणि, द्वितीयाविभक्तेः द्विवचने अपि चत्वारि रूपाणि। तर्हि आहत्य गोचि, गवाञ्चि, गो अञ्चि, गोञ्चि इति त्रीणि रूपाणि, चत्वारि रूपाणि औप्रत्यये परतः भवन्ति। सम्यक्। नवपूर्वं साधितानि, चत्वारि इमानि च साधितानि। गणना तु सुकरा एव, गणना अस्माभिः पूर्वं कृता एव वर्तते। तस्याः गणनायाः अनुसारं तत्र तत्र कथम् इमानि रूपाणि लभ्यन्ते इति अधुना प्रक्रियामुखेन अवलोक्यमानं वर्तते। सम्यक्। इदानीं नाम सुप्रत्यये परतः नवरूपाणि, औप्रत्यये परतः चत्वारि रूपाणि। द्वितीयायामपि एवमेव अवगन्तव्यम्। अं प्रत्यये परतः नवरूपाणि, औ प्रत्यये परतः च नवरूपाणि भवन्ति। इदानीं जसि शसि च व्यवस्था उच्यमाना वर्तते। सम्यक्। तत्र जसि परतः तदेव व्याख्याता कथयति शेः सर्वनामेति मूले पश्यन्तु। ततः अपि पूर्वं जश्शसोः शिः इति मूले उक्तं खलु। नाम जस् अपि च शस् इत्यनयोः स्थाने शि इति आदेशो भवति इति भावः। अतः तदेव कथयति शेः सर्वनामेति, नाम मूले द्रष्टव्यं यदि तत्र उक्तं शेः स्थानत्वान् नुम्, नाम शि सर्वनामस्थानम् इत्यनेन नुम् खलु विधीयते। अतः नुम् भवति। व्याख्याता कथयति गत्यर्थकत्वे न लोपे सति, एवं खलु। गो अञ्च इति भवति, न लोपः, अनिदितां हरोपधायाः क्ङिति इत्यनेन नकारस्य लोपः भवति। अपि च जसि शसि कति रूपाणि भवन्ति इति उक्तं द्वितीये श्लोके। त्रीणि जश्शसोः, जसि परतः त्रीणि, शसि परतः च त्रीणि, तानि साध्यमानानि सन्ति अस्माभिः। कथयति गत्यर्थकत्वे न लोपे सति शौ उगिदजाम् इति नुमि। का स्थितिः जाता तर्हि? न लोपः जातः, पुनः नकारः लब्धः। कस्मात्? उगिदजाम् इत्यनेन। गो अनच् इति तस्य नश्चेति अनुस्वारः। गो अञ्च परसवर्णः, पुनः ञकारः लब्धः भवति। अतः गत्यर्थकस्य न लोपः कृतः चेदपि प्रकृते पश्चात् नुमा ञकारः लब्धो भवति। सम्यक्। गो अञ्च इत्येव स्थितिः जायते। इ नाम जसः स्थाने कृतः इ। कथयति पूजार्थकत्वे तु अलुप्तनकारत्वान्न नुम्, नाम पूजार्थकत्वे सति नाञ्चेः पूजायाम् इत्यस्य प्रवृत्त्या तत्र नुम् न भवति। वा न वा? पूजार्थकत्वे अलुप्तनकारत्वात्, नाम नकारः तस्य न लुप्तः भवति, नुम् न इति खलु। तर्हि नकारः यदि न लुप्तः तर्हि नुम् कथं न भवितुमर्हति? नुम् केन वक्तव्यः? उगिदजां सर्वनामस्थाने धातोः। आम्, उगिदजाम् अच् अच् अचाम् इति तत्र लुप्तनकारस्य पाठः कृतः वर्तते। लुप्तनकारस्य एव अच् इत्यस्य नुम्, यत्र नकारः न लुप्तः तत्र नुम् न इत्यपि सिद्धान्तः पूर्वं पठितः वर्तते। सम्यक्। नुम् न, सम्यक्, अस्तु। किन्तु स्वाभाविकनकारस्य अनुस्वारः परसवर्णः इति भावः। नाम स्वभावतया, नाम मूलतः एव तत्र यः नकारः वर्तते उपदिष्टे धातौ, तस्य एव तत्र अनुस्वारः परसवर्णत्वं च भवति इति भावः। अतः उभयतापि मूलशब्दः समानः एव, एवं किल। कथयति गो अञ्च इत्येव लभ्यते। तदेव कथयति गतिपूजनयोः शौ अविशिष्टान्येव त्रीणि रूपाणि। अविशिष्टानि नाम अविकृतानि, तत्र भेदः नास्ति। त्रीणि रूपाणि इत्याह गतिपूजनयोस्त्रीण्येव इति उक्तं खलु। गतिपूजनयोस्त्रीणि एव इति।
अतः अवङादेशे गवाञ्चि सवर्णदीर्घे च सति। यतोहि गो अञ्च इत्येव अत्र मूलतः शब्दः। तत्र प्रकृतिभावपक्षे गो अञ्चि, प्रकृतिभावाभावे पूर्वरूपे च सति गोञ्चि इति रूपं भवति। तर्हि जसि परतः अपि इमानि त्रीणि भवन्ति, शसि परतः अपि इमानि त्रीणि रूपाणि भवन्ति। समीचीनम्। ततश्च प्रथमायां विभक्तौ द्वितीयायां च विभक्तौ सुप्रत्ययपरतः नव, औप्रत्ययपरतः चत्वारि, जस्प्रत्ययपरतः त्रीणि। नव मध्ये चत्वारि योजितानि चेत् त्रयोदश, पुनः त्रीणि योजितानि चेत् षोडश। तर्हि प्रथमायां विभक्तौ षोडशरूपाणि साधितानि, द्वितीयायामपि षोडशरूपाणि साधितानि। एतावता अस्माभिः 32 रूपाणि साधितानि वर्तन्ते। सम्यक्। इतोपि नवोत्तरशतं यथा पूर्तिं गच्छेयुः तथा साधनीयानि सन्ति। सम्यक्। अग्रे कथयति। किं कथयति इति चेत् तत्र गोचेति इदानीं तृतीयाविभक्तेः क्रमः वर्तते। तृतीयाविभक्तौ कः प्रत्ययः भवति? टा। पश्यन्तु एकवारं श्लोकं कुत्र अन्तर्भवति सः टा इति प्रत्ययः। शेषे दशके एव अन्तर्भवति। यतोहि प्रथमायां पङ्क्तौ तस्य परिगणनं न कृतं। तर्हि शेषे दशके तु कति रूपाणि भवन्ति? 4 इति उक्तं खलु। अतः टायाम् अत्र 4 रूपाणि भविष्यन्ति। कथं तानि? यद्यपि मूले वयं पठितुं शक्नुमः। गोचा, गवाञ्चा, गो अञ्चा, गोञ्चा। एवं खलु। परन्तु कथम् इमानि लभ्यन्ते? तत्र कथयति व्याख्याता। कथयति गत्यर्थकत्वे लुप्तनकारत्वात् अचः इत्यल्लोपे, एवं किल, एकमेव रूपमिति भावः। लकार नकारः लुप्यते, अचः इत्यनेन अकारस्य लोपः भवति। एवं खलु। गो च इति स्थितिः भवति। नकारस्य लोपः केन? अनिदिताम् इत्यादिना सूत्रेण। गो च टा परतः भवति, तस्य आ इति भवति, मेलनीयं गोचा, तावदेव सिद्धं रूपम्। एवं खलु। इदानीं पूजार्थकत्वपक्षे तत्र 3 रूपाणि इतोपि लप्स्यन्ते। कथयति पूजार्थत्वे तु, व्याख्याता बोधयति तत्, पूजार्थत्वे तु अलुप्तनकारत्वात्, नाम नाञ्चेः पूजायाम् इत्यनेन नकारस्य लोपः न भवति। कथयति अचः इत्यल्लोपाभावे, नाम अचः इति अल्लोपः तत्र न प्रवर्तते। अवङि प्रकृतिभावे पूर्वरूपे च 3 रूपाणि इत्याह गवाञ्चा, गोअञ्चा, गोञ्चेति। गवाञ्चा अवङादेशः क्रियते गो अञ्च आ इत्यवस्थायाम्। आ अर्थात् टाप्, टा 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 सवर्णदीर्घः। गोञ्चा, गवाञ्चा इति एकं रूपं। सम्यक्। गो अञ्चा नाम प्रकृतिभावपक्षे सर्वत्र विभाषा गोः इत्यनेन प्रकृतिभावः। एवं खलु। गो अञ्चा प्रकृतिभावाभावपक्षे पूर्वरूपे च सति गोञ्चा इति 3 रूपाणि इमानि। तर्हि पूर्वमेकं 3, नाम गत्यर्थकपक्षे एकम्, अपि च नलोपपक्षे एकं रूपं। तर्हि अत्र क्षन्तव्य 3 रूपाणि, नलोपाभावपक्षे 3 रूपाणि, आहत्य 4 रूपाणि अत्र भवन्ति इति भावः। सम्यक्। तर्हि पूर्वं 32 साधितानि खलु। तर्हि 36 रूपाणि एतावता लब्धानि वर्तन्ते। सम्यक्। भ्यामादौ अपि तत्र कथम् अग्रे रूपाणि लभ्यन्ते तदपि अस्माभिः पठिष्यते, परन्तु अग्रिमे पाठे पठिष्यते।
एतावता पठिता व्यवस्था अस्माभिः बुद्धौ सम्यक् स्थाप्येत यदि, तर्हि अग्रे इतोपि अस्माकं सरलता भविष्यति। सम्यक्। अधुना अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य। तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तनपुंसकलिङ्गप्रकरणस्यास्य अस्माकं क्रमे अष्टमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।